गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिस्सीदसादनम्। ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजयभिर्वाजनीवती धीनामवित्र्यवतु। श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते रुद्राय आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्थाय दुःखक्षयकरो भव। असाध्यसाधकस्वामिन् असाध्यं तव किं वद। रामदूतकृपां सिन्धो मत्कार्यं साधय प्रभो। अथ अष्टपञ्चाशः सर्गः। ततस्तस्य गिरे शृङ्गे महेन्द्रस्य महाबलाः अनुमत्प्रमुखा प्रीतिं हरयो जग्मुरुत्तमां। ततस्तस्य गिरे शृङ्गे महेन्द्रस्य महाबलाः अनुमत्प्रमुखा प्रीतिं हरयो जग्मुरुत्तमां। तन्ततप्रतिसंहृष्टप्रीतिमन्तं महाकपिं जाम्बवान् कार्यवृत्तान्तमुपरच्छदनिलात्मजं। कथं दृष्ट्वा त्वया देवी कथं वा तत्र वर्तते। तस्यां वासकथं वृत्तः क्रूरकर्मा दशाननः। तत्त्वतः सर्वमेतन्नः प्रब्रूहि त्वं महाकपे। श्रुतार्थाश्चिन्तयिष्यामो भूयः कार्यविनिश्चयम्। यच्चार्धस्तत्र वक्तव्यो गतैरस्माभिवात्मवान्। रक्षितव्यं च यत्तत्र भवान् व्याकरोतु नः। स नियुक्तस्ततस्तेन सम्प्रहृष्टतनूरुहा। प्रणम्य शिरसा देव्यै सीतायै प्रत्यभाषत। प्रत्यक्षमेव भवतां महेन्द्राघ्रात् क्षमाप्लुतः। उदधेर्दक्षिणं पारं काङ्क्षमाणः समाहितः। गच्छतश्च हि मे घोरं विघ्नरूपमिवाभवतु। काञ्चनं शिखरं दिव्यं पश्यामि सुमनोहरं। स्थितं पन्तानमावृत्य मेने विघ्नं च तन्नघम्। उपसङ्गम्य तं दिव्यं काञ्चनं नगसत्तमम्। कृता मे मनसा बुद्धिर्भेत्तव्योऽयं यमे मयेति च। प्रहतं च मया तस्य लाङ्गूलेन महागिरेः। शिखरं सूर्यसङ्काशं व्यशीर्यत सहस्रधा। व्यवसायं च तं बुद्ध्वा सहोवाच महागिरिः। पुत्रेति चापि मां विद्धि सखायं मातरिस्वनः। मैनाकमिति विख्यातं निवसन्तं महोदधौ। पक्षवन्तः पुरा पुत्र बभूवुः पर्वतोत्तमाः। चन्दत पृथिवीं चेरुर्बाधमानाः समन्ततः। श्रुत्वा नगानां चरितं महेन्द्रः पावकशासनः। चिच्छेद भगवान् पक्षान् वज्रेणैषां सहस्रशः। अहं तु मोक्षितस्तस्मात् तव पित्रा महात्मना। मारुतेन तदा वत्सः प्रक्षिप्तोऽस्मि महार्णवे। रामस्य च मया साह्ये वर्तितव्यमरिन्दमा। रामो धर्मभृतां श्रेष्ठो महेन्द्रसमविक्रमः। एतत् श्रुत्वा वचस्तस्य मैनाकस्य महात्मनः। कार्यमावेद्य तु गिरेरुद्यतं च मनो मम। तेन चाहमनुज्ञातो मैनाकेन महात्मना। स चाप्यन्तर्हितः शैलो मानुषेण वपुष्मत। शरीरेण महाशैलशैलेन च महोदधौ। उत्तमं जवमास्ताय शेषं पन्तानमास्थितः। ततोऽहं
सुचिरं कालं वेगेनाभ्यगमं पथि ततः पश्याम्यहं देवीं सुरसान्नागमातरं समुद्रमध्ये सा देवी वचनं मामभाषत मम वक्षप्रदिष्टस्त्वमरैर्हरिसत्तमाम् अतस्त्वां भक्षयिष्यामि विहितस्तं चिरस्य मे एवमुक्तः सुरसया प्राञ्जलिप्रणतस्थितः विवर्णवदनो भूत्वा वाक्यं चेदमुदीरयन् रामो दाशरथि श्रीमान् प्रविष्टो दण्डकावनं लक्ष्मणेन सह भ्रात्रा सीताया च परन्तपः तस्य सीताहृता भार्या रावणेन दुरात्मना तस्याः सकाशं दूतोऽहं गमिष्ये रामशासनात् कर्तुमर्हसि रामस्य साहाय्यं विषये सति अथवा मैथिलीं दृष्ट्वा रामं चाक्लिष्टकारिणम् आगमिष्यामि ते वक्त्रं सत्यं प्रतिशृणोमि ते एवमुक्त्वा मया सा तु सुरसा कामरूपिणीम् अब्रवीन्नातिवर्तेत कश्चिदेशपरो मम एवमुक्तः सुरसया दशयोजनमायतः ततोऽर्धगुणविस्तारो बभूवाहं क्षणेन तु मत्प्रमाणादिकं चैव व्याधितं तु मुखं तया तद्दृष्ट्वा व्याधितं शास्यं ह्रस्वं ह्यकरवं वपुः तस्मिन् मुहूर्ते च पुनर्बभूवाङ्गुष्टमात्रकः अभिपत्यासु सद्वक्त्रं निर्गतोऽहं ततः क्षणात् अब्रवीसुरसा देवी स्वेन रूपेण मां पुनः अर्धसिद्ध्यै हरिश्रेष्ठ गच्छ सौम्य यदा सुखं समानय च वैदेहीं राघवेन महात्मना सुखी भव महाबाहो पीतास्मि तव वानर ततोऽहं साधु साध्वीति सर्वभूतैः प्रशंसितः ततोऽन्तरिक्षं विपुलं प्लुतोऽहं गरुडो यथा छायामे निगृहीता च न च पश्यामि किञ्चन सोऽहं विगतवेगस्तु दिशो दश विलोकयन् न कञ्चित् तत्र पश्यामि येन एपहृता गतिः ततो मे बुद्धिरुत्पन्ना किन्नाम गगने मम ईदृशो विघ्नमुत्पन्नो रूपं यत्र न दृश्यते अधो भागेन मे दृष्टिः शोचता पातिता मया तदो द्राक्षमहं भीमां राक्षसीं सलिलेशयां प्रहस्य च महानादमुक्तोऽहं भीमया तया अवस्थितमसम्भ्रान्तमिदं वाक्यमशोभनं क्वासिकन्ता मया कायक्षुदितायां ममेप्सितः भक्षप्रीणय मे देहं चिरमाहारवर्जितं भाडमित्येव तां वाणीं प्रत्यगृह्णामन्महं ततः अस्य प्रमाणादधिकं तस्या कायमपूरयम् तस्याश्चास्यं महद्भीमं वर्धते मम भक्षणे न च मां साधु बुबुधे मम वा विकृतं कृतं ततोऽहं विपुलं रूपं संक्षिप्य निमिषान्तरात् तस्य हृदयमादाय प्रपतामि नभस्थलं सा विसृष्टभुजा भीमा पपातलवनाम्भसी मया पर्वतसङ्काशा निकृत्तहृदया सती शृणोमि खगतानां च सिद्धानां चरणैः सह राक्षसी सिंहिका भीमा क्षिप्रं हनुमता हता तां हत्वा पुनरेवाहं कृत्यमात्ययिकं स्मरन् गत्वा चाहं महाध्वानं पश्यामि नगमण्डितं दक्षिणं तेरमुदधेर्लङ्का यत्र च सा पुरीम् अस्तं दिनकरे याते रक्षसां निलयं पुरं प्रविष्टोऽहमविज्ञातो रक्षोभिर्भीमविक्रमैः तत्र प्रविशतश्चापि कल्पान्तघनसन्निभाम् अट्टहासं विमुञ्चन्ति नारी काप्युत्थिता पुरः
जिगां सन्तीं ततस्तान्तुज्ज्वलदग्निशिरोरुहाम् सव्यमुष्टिप्रहारेण पराजित्य सुभैरवां प्रदोषकाले प्रविशं भीतयाहं तयोदितः अहं लङ्कापुरी वीरनिर्जिता विक्रमेण ते यस्मात् तस्मात् विजेतासि सर्वरक्षां सशेषतः तत्राहं सर्वरात्रं तु विचिन्वन् जनकात्मजां रावणान्तःपुरगतो न चाप्यस्यं समुद्यमाम् न चापश्यं सुमध्यमां ततः सीतामपश्यंस्तु रावणस्य निवेशने शोकसागरमासाद्य न पारमुपलक्षये शोचिता च मया दृष्टं प्राकारेण समावृतं काञ्चनेन विकृष्टेन गृहोपवनमुत्तमं सप्राकारमवप्लुत्य पश्यामि बहुपादपम् अशोकवनिका मध्ये शिंशुपापादपो महान् तमारुह्य च पश्यामि काञ्चनं कदलीवनम् अदूरे शिंशुपावृक्षात् पश्यामि वरवर्णिनीं श्यामां कमलपत्राक्षीमुपवासकृशाणां तदेकवाससंवीतां रजोद्वस्तशिरोरुहां शोकसन्तापदीनाङ्गीं सीतां भर्तृहिते स्थितां राक्षसेभिर्विरूपाभिक्रूराभिरभिसंवृतां मांसशोणितभिक्षाभिर्व्याघ्रीभिर्हरिणीमिव सामायां राक्षसी मध्ये तज्यमाना मुहुर्मुहुः एकवेणीधरादीना भर्तृचिन्तापरायणां भूमिशय्या विवर्णाङ्गी पद्मिनीव हिमागमे रावणाद्विनिवृत्तार्धा कथञ्चिन्मृगशाभाक्षी तोर्णमासादिता मया तां दृष्ट्वा तादृशीं नारीं रामपत्नीं यशस्विनीं तत्रैव शिंशुपावृक्षे पश्यन्नहमवस्थितः ततो हलहलाशब्दं काञ्चीनूपुरमिश्रितं शृणोम्यधिकगम्भीरं रावणस्य निवेशने ततोऽहं परमोद्विग्नः स्वं रूपं प्रतिसंहरन् अहं तु शिंशुपावृक्षे पक्षीवगहने स्थितः ततो रावणदाराश्च रावणश्च महाबलः तन्देशं समनुप्राप्ता यत्र सीता भवत्स्थिता तद्दृष्ट्वा दवरारोह सीता रक्षो महाबलम् सङ्कुच्योरोस्तनौ पीनौ बाहुभ्यां परिरभ्य च व्यत्रस्तां परमोद्विग्नां वीक्षमाणां ततस्ततः त्राणं किञ्चिदपश्यन्तीं वेपमानां तपस्विनीं तामुवाच दशग्रीवः सीतां परमदुःखिताम् अवाक्षिरा प्रपतितो बहुमन्वस्वमामिति यदि चेत्त्वं तु दर्पान्मां नाभिनन्दसि गर्विते द्वौ मासावन्तरं सीते पास्याभिरुदिरन्तव एतत् श्रुत्वा वचस्तस्य रावणस्य दुरात्मनः उवाच परमक्रुद्धा सीता वचनमुत्तमं राक्षसाधमरामस्य भार्यामयत तेजसः इक्ष्वाकुकुलनादस्य सुषां दशरथस्य च अवाच्यं वदतो जिह्वा कदन्न पतिता तव किञ्चिद्वीर्यं तव नार्य यो मां भर्तुरसन्निधौ अपहृत्यागतः पापतेनादुष्टो महात्मना न त्वं रामस्य सदृशो दास्येऽप्यस्य न युज्यसे यज्ञीयः सत्यवादी च रणश्लाघी च राघवः जानक्या परुषं वाक्यमेव मुक्तो दशाननः जज्वाल सहसा कोपाच्युतास्तैव पावकः विवर्त्य नयने क्रूरे मुष्टिमुद्यम्य दक्षिणं मैथिलीं हन्तुमारब्धः स्त्रीभिर्हाहाकृतं तथा स्त्रीणामध्यासमुत्पत्य तस्य भार्या दुरात्मनः वरामन्दोदरी नाम तया स प्रतिषेदितः मुक्तश्च मधुरां वाणीं तया स मदनार्दितः सीतया तव कार्यं महेन्द्रसमविक्रमां देवगन्धर्वकन्याभिर्यक्षकन्याभिरेव च
सार्धं प्रभो रमस्वेह सीतया किं करिष्यसि ततस्ताभिः समेताभिर्नारेभिः स महाबलः प्रसाद्य सहसा नीतो भवनस्वं निशाचरः याते तस्मिन् दशग्रीवे राक्षस्यो विकृताननाः सीता निर्भस्ययामासुर्वाक्यै क्रूरैः सुदारुणैः तृणुवद्भाषितं तासां गणयामास जानकी गर्जितं च तदा तासां सीतां प्राप्य निरर्धकं वृथा गर्जितनिश्चेष्टा राक्षस्य पिशिताशनाः रावणाय संसुप्ताः सीताद्यवसितं महत् ततस्ताः सहिताः सर्वा विहताशा निरुध्यमाः परिक्षिप्य समन्तात्तां निद्रावचमुपागताः तासु सैव प्रसुप्तासु सीता भर्तृहिते रतां विलप्य करुणन्दीमा प्रसृशोष सुदुःखितां तासामद्याः समुत्थाय त्रिजटा वाक्यमब्रवीत् आत्मानं खादत क्षिप्रं न सीता विनशिष्यति जनकस्यात्मजा साध्वी स्नुषा दशरथस्य च स्वप्नो ह्यद्य मया दृष्टो दारुणो रोमहर्षणः रक्षसाञ्च विनाशाय भर्तुरस्याजयाय च अलमस्मात् परित्रातुं राघवात् राक्षसी गणम् अभियाचामवैदेही मेत्तद्धि मम रोचते यस्याहेवं यदस्वप्नो दुःखिताया प्रदृश्यते सा दुःखैर्विविधैर्मुक्ता सुखमाप्नोत्यनुत्तमम् प्रणिपात प्रसन्ना हि मैथिली जनकात्मजा ततः सा ह्रीमती बाला भर्तुर्विजयहर्षिता अवोचद्यदि तत्तद्यं भवेयं शरणं ह्यवः ताञ्चाहं तादृशीं दृष्ट्वा सीताया दारुणां दशां चिन्तयामास विक्रान्तो न च मे निर्वृतं मनः सम्भाषणार्थं च मया जनक्या चिन्तितो विधिः इक्ष्वाकूणां हि वंशस्तु ततो मम पुरस्कृतः श्रुत्वा तु गदितां वाचं राजर्षिगणपूजितां प्रत्यभाषतमां देवी बाष्पैः पिहितलोचनां कस्त्वङ्केन कथञ्चेह प्राप्तो वानरपुङ्गवां का च रामेण ते प्रीतिस्तन्मे शंसितुमर्हसि तस्यास्तद्वचनं श्रुत्वा यहमप्यब्रहं वचः देवी रामस्य भर्तुस्ते सहायो भीमविक्रमः सुग्रीवो नाम विक्रान्तो वानरेन्द्रो महाबलः तस्य मां विद्धि भृत्यं त्वं हनुमन्तमिहागतं भद्राहं प्रहितस्तुभ्यं रामेणाक्लिष्टकर्मणा इदं च पुरुषौ व्याघ्रः श्रीमान् दाशरथि स्वयम् अङ्गुलीयमभिज्ञानमदातुभ्यं यशस्विनीं तदिच्छामि त्वया ज्ञप्तं देवि किं करवाण्यहं रामलक्ष्मणयोः पार्श्वं नयामि त्वां किमुत्तरम् एतत् श्रुत्वा विदित्वा स सीता जनकनन्दिनीम् आह रावणमुत्साद्य राघवो मान्नयत्वितीं प्रणम्य शिरसा देवी महमार्यामनिन्दितां राघवस्य मनोह्लादमभिज्ञातमयाशिषम् अधमामब्रवीत् सीता गृह्यतामयमुत्तमः मणिर्ये नमः बाहू रामस्त्वां बहुमन्यते इत्युक्त्वा तु वरारोह मणिप्रवरमद्भुतं प्रायच्छत्परमो दिग्ना वाचा मां सन्धिदेशः ततस्तस्यै प्रणम्याहं राजपुत्रैर्समाहितः प्रदक्षिणं परिक्राम्यहाभ्युद्गतमानसः उक्तोऽहं पुनरेवेदं निश्चित्य मनसा तया हनुमान्मुहूर्तान्तं वक्तुमर्हसि राघवे यदा श्रुत्वैव न चिरात्ताहुवौ रामलक्ष्मणौ सुग्रीवसहितौ वीरा उपेयातां तदा कुरु यद्यन्यदा भवेत्
यद्यन्यदा भवेदेतद्यौमासौ जीवितं मम न मां द्रक्ष्यति काकुत्सोऽहं म्रिये साहमनाधवतु तच्छ्रुत्वा करुणं वाक्यं क्रोधो मामभ्यवर्तत उत्तरं च मया दृष्टं कार्यशेषमनन्तरं ततो वर्धत मे कायस्तदा पर्वतसन्निभः युद्धकाङ्क्षी वनं तच्च विनाशयितुमारभे तद्भग्नं वनषण्डं तु भ्रान्तस्तमृगद्विजं प्रतिबुद्धा निरीक्षन्ते राक्षस्यो विकृताननाः मां च दृष्ट्वा वने तस्मिन् समागम्य ततस्ततः ताः समभ्याग्यताः क्षिप्रं रावणाया च चक्षिरे राजन्वनमिदं दुर्गं तव भग्नं दुरात्मनां वानरेण ह्यभिज्ञाय तनवीर्यं महाबलः दुर्बुद्धेस्तस्य राजेन्द्र तव विप्रियकारिणः वदमाज्ञापय क्षिप्रं यदासौ विलयं व्रजेतुं तच्छ्रुत्वा राक्षसेन्द्रेण विसृष्टा वृषदुर्जयाः राक्षसा किङ्करा नाम रावणस्य मनोनुगाः तेषामशीतिसाहस्रं शूलमुद्गरपाणिनां मया तस्मिन् वनोद्देशे परिगेन निषोदितं तेषां तु हतशेषाये ते गत्वा लघुविक्रमाः निहन्तञ्च महत्सैन्यं रावणाया च चक्षिरे ततो मे बुद्धिरुत्पन्ना चैत्रप्रासादमाक्रमम् तत्रस्तान् राक्षसान् हत्वा 100 स्तम्भेन वै पुनः ललामभूतो लङ्काया स च विध्वंसितो मया ततः प्रहस्तस्य सुतं जम्बुमालिनमादिशतु राक्षसैर्बहुविस्तार्दं घोररूपैर्भयानकैः तमहं बलसम्पन्नं राक्षसं कोविदं परिगेनातिघोरेण सोदयामि सुहानुगम् तच्छ्रुत्वा राक्षसेन्द्रस्तु मन्त्रिपुत्रान् महाबलान् पदातिबलसम्पन्नाः प्रेषयामास रावणः परिगेनैव तान् सर्वान् नयामि यमसाददम् मन्त्रिपुत्रान् तान् श्रुत्वा समरे लघुविक्रमान् पञ्चसेनाग्रगान् शूरान् प्रेषयामास रावणः तानहं सह सैन्यान् वै सर्वानेवाभ्यसूदयं ततः पुनर्दशग्रीवः पुत्रमक्षं महाबलं बहुभिः राक्षसैः सार्धं प्रेषयामास रावणः तन्तु मन्दोदरी पुत्रं कुमारं रणपण्डितं सहसाकं समुत्क्रान्तं पादयोश्च गृहीतवान् शर्मासिनं शतगणं छन्नासिनं शतगुणं भ्रामयित्वा व्यपेशयम् तमक्षमागतं भग्नं निशम्य सदशाननः तत इन्द्रजितं नाम द्वितीयं रावणः सुतं सुसंक्रुद्धो बलिनं युद्धदुर्मदं तस्याप्यहं बलं सर्वं तञ्च राक्षसपुङ्गवम् नष्टौ जसं रणे कृत्वा परं हर्षमुपागमं महता हि महाबाहुः प्रत्ययेन महाबलः प्रेषितो रावणेनैव सह वीरैर्मदोत्कटैः सोऽविसह्यं हि मां बुद्ध्वा स्वसैन्यं चावमर्दितं ब्राह्मेणास्त्रेण स तु मां प्राबध्नाच्चातिवेगितः रज्जुभिश्चापि बध्नन्ति ततो मां तत्तराक्षसाः रावणः समीपं च गृहीत्वा मामुपानयन् दृष्ट्वा सम्भाषितश्चाहं रावणेन दुरात्मनां पृष्टश्च लङ्कागमनं राक्षसानां च तं वधं तत्सर्वं च मया तत्तसीतार्धमिति जल्पितम् अस्याहं दर्शनाकाङ्क्षी प्राप्तस्त्वद्भवनं विभो मारुतस्यौरसपुत्रो वानरो हनुमानहं रामदूतं च मां विद्य सुग्रीवसचिवं कपिं सोऽहं दूत्येन रामस्य तत्सकाशमिहागतः सुग्रीवश्च महातेजा सत्त्वां कुशलमब्रवीत् धर्मार्धकामसहितं हितं पत्यमुवाच च
वसतोरुक्यमौके मे पर्वते विपुलद्रुमे राघवो रणविक्रान्तो मित्रत्वं समुपागतः तेन मे कथितं राज्ञा भार्या मे रक्षसाहृता तत्र साहाय्यमस्माकं कार्यं सर्वात्मना त्वया मया च कथितं तस्मै वालिनश्च वदं प्रति तत्र साहाय्यहेतोर्मे समयं कर्तुमर्हसि वालिना हृतराज्येन सुग्रीवेण सह प्रभुः चक्रेऽग्निसाक्षिकं सख्यं राघवः सह लक्ष्मणः तेन वालिनमुत्पाट्य शरेणैकेन संयुगे वानराणां महाराजः कृतः सप्लवतां प्रभुः तस्य साहाय्यमस्माभिः कार्यं सर्वात्मना त्विह तेन प्रस्तापितस्तुभ्यं समीपमिह धर्मतः क्षिप्रमाणीयतां सीता धीयतां राघवाय च यावन्नहरयो वीरा विदमन्ति बलं तव वानराणां प्रभावो हि न केन विदितः पुरा देवतानां सकाशं च ये गच्छन्ति निमन्त्रिताः इति वानरराजस्त्वामहेत्यभिहितो मया मामैक्षत ततः क्रुद्धश्चक्षुषा प्रदहन्निव तेन वद्योऽहमाज्ञप्तो रक्षस्व रौद्रकर्मणां मत्प्रभावमविज्ञाय रावणेन दुरात्मनां ततो विभीषणो नाम तस्य भ्राता महामतिः तेन राक्षसराजोऽसौ याचितो मम कारणात् नैवं राक्षसशार्दूलत्यज्यतामेष निश्चयः राजशास्त्रव्यपेतो हि मार्गः संसेव्यते त्वया दूतवध्यानदुष्टा हि राजशास्त्रेषु राक्षसा दूतेन वेदितव्यं च यदार्धं हितवादिनां सुमहत्यपराधेऽपि दूतस्यातुलविक्रमां विरूपकरणं दृष्टं नवोऽस्तीह शास्त्रतः विभीषणेनैव मुक्तो रावणः सन्ति देशतां राक्षसानेतदेवास्य लाङ्गूलं दह्यतामिति ततस्तस्य वच श्रुत्वा मम पुच्छं समन्ततः वेष्टितं शनवल्कैश्च कार्पासजैपटैः राक्षसा सिद्धसन्नाहास्ततस्ते चण्डविक्रमाः तदा दह्यन्तमे पुच्छं निघ्नन्तः काष्ठमुष्टिभिः बध्यस्य बहुभिः पाशैर्यन्त्रितस्य च राक्षसैः ततस्ते रक्षसा शूरा बद्धं मामग्निसंवृतम् अघोषयन् राजमार्गे नगरद्वारमागतः ततोऽहं सुमहद्रूपं संक्षिप्य पुनरात्मनः विमोचयित्वा तं बन्धं प्रकृतिस्तस्त्यतः पुनः आयसं परिगं गृह्य तानि रक्षांस सोदयं ततस्तन्नगरद्वारं वेगनाप्लुतवानहं पुच्छेन प्रदीप्तेन तां पुरीं साट्टगोपुरां दह्यं यः सम्भ्रान्तो युगान्ताग्निरिव प्रजाः ततो मे ह्यभवन्त्रासो लङ्कां दग्धां समीक्ष्यतु विनष्टा जानकी व्यक्तं न ह्यदग्धप्रदृश्यते लङ्कायां कश्चिदुद्देशः सर्वा भस्मीकृता पुरीं दहता च मया लङ्कां दग्धा सीता न संशयः रामस्य हि महत्कार्यं मयेदं विदतीकृतम् इति शोकसमाविष्टस्यन्तामहमुपागतः अदहं वाचमश्रौषं शारणानां शुभाक्षरां जानकी न च दग्धेति विस्मयोदन्तवासिनां ततो मे बुद्धिरुत्पन्ना श्रुत्वा तामद्भुताङ्गिरिम् अदग्धा जानकी त्वेव निमित्तैश्चोपलक्षितां दीप्यमाने तुलाङ्गूलेन मां दहति पावकः हृदयं च प्रहुष्टं मे वातास्वरविगन्धिनः तैर्निमित्तैश्च दृष्टार्धैः कारणैश्च महागुणैः ऋषिवाक्यैश्च सिद्धार्थैरभवं हृष्टमानसः
पुनर्दृष्ट्वा च वैदेहीं विशुष्टश्च तया पुनः ततः पर्वतमासाद्य तत्रारिष्टमः पुनः प्रतिप्लवनमारेभे युष्मद्दर्शनकाङ्क्षया ततः पवनचन्द्रार्कसिद्धगन्धर्वसेवितं पन्थानमहमाक्रम्य भवतो दृष्टवानिह राघवस्य प्रभावेन भवतां चैव तेजसा सुग्रीवस्य च कार्यार्थं मया सर्वमनुष्ठितम् एतः सर्वमया तत्त यदावदुपपादितम् अत्र यन्न कृतं शेषं तस्सर्वं क्रियतामिति एतः सर्वं मया तत्र यदावदुपपादितम् अत्र यन्न कृतं शेषं तस्सर्वं क्रियतामिति इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 58 सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् अनुमन्यत्नमास्ताय दुःखक्षयकरो भव। अथ 59तमः सर्गः। यददाख्यायतः सर्वं हनुमान् मारुतात्मजः भूयस्समुपसक्रामवचनं वक्तुमुत्तरम् एतदाख्यायतः सर्वं हनुमान् मारुतात्मजः भूयस्समुपचक्रामवचनं वक्तुमुत्तरम् सफलो राघवोद्योगः सुग्रीवस्य ससम्भ्रमः शीलमासाद्य सीताया मम च प्रवणं मनः तपसा धारये लोकान् क्रुद्धो वा निर्दहेदपि सर्वदाति प्रबुद्धोऽसौ रावणो राक्षसाधिपः तस्य तां सुसतो गात्रं तपसा न विनाशितं न तदग्निशिखा कुर्या संसृष्टा पाणिना सती जनकस्यात्मजा कुर्यात् यत्क्रोधकलुषीकृतां जाम्बवत्प्रमुखान् सर्वानुपज्ञाप्य महाहरिम् अस्मिन्नेवं गते कार्ये भवतां च निवेदिते न्याय्यं सह वैदेह्या द्रष्टुन्तौ पार्थिवात्मजौ अहमेकोऽपि पर्याप्तः सराक्षसगणां पुरीं तां लङ्कां तरसा हन्तुं रावणं च महाबलं किं पुनः सहितो वीरैर्बलवद्भिः कृतास्तैप्लवगैः शूरैर्भवद्भिर्विजयैषिभिः अहं तु रावणं युद्धे ससैन्यं सपुरःसरं सह पुत्रं वदिष्यामि सहोदरयुतं युधिं ब्रह्ममैन्द्रं च रौद्रं च वायव्यं वारुणं तथा इति चक्रजितोऽस्त्राणि दुर्निरीक्षाणि संयुगे तान्यहं विदमिष्यामि निहमिष्यामि राक्षसान् भवतामभ्यनुज्ञातो विक्रमो मे ऋणद्दितं मया तुला विसुष्टा हि शैलवृष्टिर्निरन्तरा देवानपि रणे हन्यात् किं पुनस्तान्निचाशरान् सागरोऽप्यति याद्वेलं मन्दरप्रचलेदपि न जाम्बवन्तं समरे कम्पयेदरिवाहिनीं सर्वराक्षससङ्गानां राक्षसाये च पूर्वकम् अलमेको विनाशाय वीरो बालिसुतः कपिः पनसस्योरुवेगेन नीलस्य च महात्मनः मन्दरोऽपि विशीर्येते किं पुनर्युधि राक्षसाः सह देवासुरयुक्षेषु गन्धर्वोरगपक्षिषु महेन्द्रस्य प्रतियोद्धारं शंसतद्विविधस्य वाम् अश्विपुत्रौ महाभागावेतौ प्लगवसत्तमौ एतयो प्रतियोद्धारं न पश्यामि रणाजिरे पितामहवरोऽस्येकात् परमं दत्तमास्तितौ
अमृतप्रासिनो वेतौ सर्ववानरसत्तमौ अश्विनोर्माननार्दं हि सर्वलोकपितामहः सर्वावद्यत्वमतुलमनयोर्दत्तवान् पुरा वरोस्येकेन मत्तौ च प्रमद्य महतीं च मूं सुरानाममृतं वीरौ पीतवन्तौ प्लवङ्गमौ एतावेह विसङ्क्रुद्धौ सवाजिरदकुञ्जरां लङ्कान्नाशयितुं शक्तौ सर्वे तिष्ठन्तु वानराः मयैव निहता लङ्का दग्धा भस्मीकृता पुनः राजमार्गेषु सर्वत्र नाम विश्रावितं मया जयत्यतिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेनाभिपालितः अहं कोसलराजस्य दासः पवनसम्भवः हनुमानिति सर्वत्र नाम विश्रावितं मया अशोकवनिका मध्ये रावणस्य दुरात्मनः अधस्ताशिंशुपा वृक्षे साध्वी करुणमास्थिता राक्षसी विपरिवृता शोकसन्तापकर्षिता मेघलेखा परिवृता चन्द्रलेखे वनिष्प्रभा अचिन्तयन्ती वैदेही रावणं बलदर्पितं पतिव्रता च शुश्रोणी अवष्टब्दा च जानकीम् अनुरक्ता हि वैदेही रामं सर्वात्मना शुभाम् अनन्यचित्ता रामे च पौलोमेव पुरन्दरे तदेकवासः संवीता रजोद्वस्ता तदैव च शोकसन्तापदीनाङ्गी सीता भर्तृहिते रता समां सामया राक्षसी मध्ये तर्जमाना मुहुर्मुहुः राक्षसी विर्विरूपाभिर्दृष्टा हि प्रमदावने एकवेणीधरा दीना मृत्युचिन्तापरायणाम् अदस्यय्या विवर्णाङ्गी पद्मिनी वैमागमे रावणाद्विनिवृत्ताद्दा मर्तव्यकृतनिश्चया कथञ्चिन् मृगशाभाक्षी विश्वासमुपादिता ततः सम्भाषिता चैव सर्वमर्दं च दर्शिता रामसुग्रीवसख्यं च श्रुत्वा प्रीतिमुपागता नियतः समुदाचारो भक्तिर्भर्तरिचोत्तमां यन्न हन्ति दशग्रीवं समहात्मा कृतागसं निमित्तमात्रं रामस्तु वदे तस्य भविष्यति सा प्रकृत्यैव तन्वङ्गी तद्वियोगाच्च कर्षिता प्रतिपत्पाठशीलस्य विद्येव तनुताङ्गताम् एवमास्ते महाभागा सीता शोकपरायणा यदत्र प्रतिकर्तव्यं तत्सर्वमुपपद्यताम् प्रतिपत्पाठशीलस्य विद्येव तनुताङ्गताम् एवमास्ते महाभागा सीता शोकपरायणा यदत्र प्रतिकर्तव्यं तत्सर्वमुपपद्यताम् इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 59तमः सर्गः समाप्तम्। आपदामहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् हनुमन्यत्नमास्ताय दुःखक्षयकरो भव। अधषष्टितमः सर्गः तस्य तद्वचनं श्रुत्वा वालिसूनुरभाषत अयुक्तं तु विना देवीं दृष्टवद्भिश्च वानराः समीपं गन्तुमस्माभिराघवस्य महात्मनः दृष्टा देवी न चानीता इति तत्र निवेदनम् अयुक्तमिव पश्यामि भवद्भिस्ख्यातविक्रमैः न हि न प्लवने कश्चिन्नापि कश्चित् पराक्रमे तुल्यः सामरदैत्येषु लोकेषु हरिसत्तमाः तेष्वेवं हतवीरेषु राक्षसेषु हनुमता किमन्यदत्र कर्तव्यं गृहीत्वा यामजानकीं तमेवं कृतसङ्कल्पं जाम्बवान् हरिसत्तमः उवाच परमप्रीतो वाक्यमर्धवदर्दवितो न तावदेषामतिरक्षमाणो यदा भवान् पश्यति राजपुत्र
यदा तु रामस्य मतिर्निविष्टां तदा भवान् पश्यतु कार्यसिद्धिं न तावदेषामतिरक्षमाणो यदा भवान् पश्यति राजपुत्र यदा तु रामस्य मतिर्निविष्टा तदा भवान् पश्यतु कार्यसिद्धिम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे षष्टितमः सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् अनुमन्यत्नमास्थाय दुःखक्षयकरो भव। यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तमः। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यः सकलं परस्मै नारायणायेति समर्पयामि। श्रीमन्नारायणायेति समर्पयामि। सर्वं श्रीकृष्णार्पणमस्तु। श्रीरघुनन्दन परब्रह्मणे नमः। ॐ शान्तिः शान्तिः शान्तिः।